Krishna. My name is Abhigya. Jai Srila Prabhupada. Hare Krishna. Today I'm going to chant the 9th chapter of Bhagavad Gita. How old are you? I'm 7 years old. Atha navamodhyayah. श्री भगवान उवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययं अश्रद्धधानः पुरुषा धर्मस्यास्य परंतप अप्राप्य माम निवर्तन्ते मृत्यु संसार वत्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तिष्ववस्थितः न च मत्स्थानि कर्माणि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् You want me to prompt you? Nacha. Nacha matsthani karmani. Nacha mam. Nacha mam tani karmani. Nibadhanti dhananjaya. Udasina vadasinam. Asaktam teshu karmasu. Mayadhakshena prakritihi. Suyate sacharacharam. Hetunanena kaunteya. Jagadvi parivartate. अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोघाशामोघकर्माणो मोघज्ञानाभिचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रुताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् तेतं पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोंकार ऋक्सामयजुरेव च गतिर्भर्ता प्रभु साक्षी निवास शरणं सुहृद् प्रभव प्रलयस्थानं निदानं बीजमव्ययं तपाम्यहमहं
वर्षम् निघृणाम्युत्सृजामि च अमृतम् चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या माम् सोमपाः पूत पापा यज्ञैरिष्ट्वा स्वर्गतिम् प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तम् भुक्त्वा स्वर्गलोकम् विशालम् क्षीणे पुण्ये मर्त्यलोकम् विशन्ति एवम् त्रैधर्ममनुप्रपन्ना गतागतम् काम कामा लभन्ते अनन्याश्चिन्तयन्तो माम् ये जना पर्युपासते तेषाम् नित्याभियुक्ता माम् योगक्षेमम् वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्त च प्रभुरेव च न तु मामभिजानन्ति तत्त्वनाथश्च वन्ति ते यान्ति देवव्रता देवा देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रम् पुष्पम् फलम् तोयम् यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः ते यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्यमदर्पणम् शुभाशुभ फलैरेवम् मोक्षसे कर्म बन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु माम् भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् शूराचारो भजते वामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति अहम् नो माम् हि Mam hi. What is the other name of Arjuna? Mam hi partha vyapashritya. Ye pisyu papa yonayah स्त्रियो वैश्यास्तथा शूद्रास् ते पियान्ति परां गतिम् किं पुनर् ब्राह्मणाः पुण्या यजन्ते श्रद्धया किं पुनर् ब्राह्मणाः पुण्या डिवोटी भक्ता राजर्षयस्तथा अनित्यमसुखं लोकम् इमं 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 राजर्षयः नमः।
You say again, Kim Punar. Kim Punar Brahmana Punya Bhakta Bhakta Rajashayas Tatha Anityam Asukam Lokam Imam Praptya Imam Praptya Bhajasya Maam Imam Praptya Bhajasya Maam Then Maam Hipa Manmana Manmana Bhava Madhakto Madhyajina Madhyajimam Namaskuro Maam Maam Hi Maam Evai Maam Evaishyasi Yuktvaivam Soul Atma Mam Matarayanaha Beautiful Haribol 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 Hare Krishna Hare Krishna Jai Jai Shri Prabhupada Jai Shri Radhe Jai Shri Radhe